अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्री शनिदेवाय केशवसुताय प्रसारिणं नीलसंख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्।
अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्। अस्य श्रीशनिदेवाय केशवसुताय प्रसारिणं नीलसङ्ख्याय विशालनेत्राय धनं प्रदाय च नमामि तम्।